नमः सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। वृद्धिरादैच अदेङ्गुणः इको गुणवृद्धि न धातुलोप अर्धधातुके ङिति च दीधीवे वीटां हलोऽनन्तराः संयोगः मुखनासिकावचनोऽनुनासिकः तुल्यास्य प्रयत्नं सवर्णं नाज्झलौ ईदूदे द्विवचनं प्रगृह्यम् अदसोमात् शे निपात एका जनाङ् ओत् सम्बुद्धौ शाकल्यस्येतावनार्षे उञ्यः ऊ ईदूतौ च सप्तम्यर्थे दाधाघ्वदाप् आद्यन्तवदेकस्मिन्। पञ्चमाध्यायः गतवर्गे आरब्धः, यत्र अस्माभिः अच् सन्धिप्रकरणस्य अन्तिमः भागः अधीयमानः अस्ति। तत्र कैश्चित् अत्र स्लैड्स् विषये पृष्टं। मया गतवर्गात् पूर्वं केवलं प्रथम-द्वितीयपाठयोः स्लैड्स् प्रेषितमासीत्। सम्पूर्णस्य अध्यायस्य अद्य स्थापनीयमासीत्, किन्तु कश्चन टेक्निकल समस्या जाता, अतः श्वः कोर्स् पेज् मध्ये अपि अपलोड् करिष्यामि। सर्वेभ्यः ईमेल् द्वारा अपि प्रेषयिष्यामि। अभ्यासाः तु तत्र प्रथमवर्गस्य तत्र दत्ताः सन्ति, द्वितीयवर्गस्य अपि तत्र लभ्यन्ते। श्वः अभ्यन्तरे सर्वमपि तत्र आरोपयिष्यते। गतवर्गे अस्माभिः पररूपसन्धेः नियमद्वयम् अधीतम्। एङि पररूपम् इति सूत्रम्। अवर्णान्तादुपसर्गात् एङादौ धातौ परे पररूपम् एकादेशः भवति इति सूत्रार्थः। यत्र उपसर्गः अकारान्तः भवति, अग्रे धातुरूपम् एङादि अर्थात् एकारादिः अथवा ओकारादिः धातुरूपं भवति, तत्र पररूपं भवति इति सूत्रार्थः। उदाहरणानि अपि दृष्टानि। प्र एजते प्रेजते, तत्र एज्र इति धातुः, एजते इति रूपं, प्र इति उपसर्गः, अकारादेकारे परे वृद्धिं बाधित्वा अनेन पररूपं विधीयते। एवमेव उप ओषति उपोषति इत्यत्र उष धातुः, तस्य रूपम् ओषति इति। ओकारे परे उप इति उपसर्गस्य अकारः अस्ति, उभयोः स्थाने पररूपम् ओकारः आदेशः भवति इति सूत्रार्थः। ततश्च अन्यत् वार्तिकम् अस्ति पररूपं बोधयितुं शकन्ध्वादिषु पररूपं वाच्यम् इति। तच्च टेः टी संज्ञा यस्य अस्ति तस्य पररूपं भवति, न केवलम् अन्तिमवर्णस्य। सामान्यतः अस्माभिः दृश्यते एकस्य वर्णस्य पूर्वः एकः वर्णः, परः एकः वर्णः, उभयोः स्थाने एकादेशः इति। अत्र तु पूर्वत्र यत् पदमस्ति तस्य टी भागः स्वीकरणीयः इति उच्यते। तदर्थं टी इत्युक्ते किम् इति अस्माभिः ज्ञातम्। अचोन्त्यादि टी इति सूत्रम्। अचां मध्ये यः अन्त्यः सः आदिः यस्य तत् टिसंज्ञं स्यात् इति टिसंज्ञा उच्यते। यत्र कुत्रापि पदे बहवः अज्वर्णाः सन्ति, तत्र अन्तिमः यः अज्वर्णः अस्ति तस्मादारभ्य सः आदिः यस्य, तस्मादारभ्य अग्रे ये हल् वर्णाः सन्ति तेषां समुदायः अचः, अन्तिमादचः आरभ्य यः वर्णसमुदायः तत्र विद्यते तस्य टी इति संज्ञा भवति। अतः सुपथिन् इति यदि
शब्दः तत्र इन् इत्यस्य टिसंज्ञा भवति। यदि अजन्तः अस्ति तर्हि केवलम् अचः एव टिसंज्ञा भवति इति निर्णयः। एतद् ज्ञात्वा अग्रे शकन्ध्वादिषु पररूपं वाच्यम् इति वार्तिकं दृष्टम्। शकन्ध्वादिः इति कश्चित् गणः, तस्मिन् गणे ये शब्दाः पठिताः तेषां सिद्ध्यर्थं पररूपं वक्तव्यम् इति वार्तिककारस्य आशयः। अत्र सिद्धपदानि एव दीयन्ते, पूर्वं किं परं किम् इति नोच्यते, साक्षात् सिद्धरूपं प्रदर्श्यते। तत्र यथायोग्यं प्राप्तं सन्धिं बाधित्वा पररूपं भवति इति वक्तव्यम् इति वार्तिकस्य आशयः। तत्र यानि यानि पदानि सन्ति तानि अपि दृष्टानि। शकन्धुः, कर्कन्धुः, सीमन्तः, हलीशा, मनीषा, लाङ्गलीशा, पतञ्जलिः, सारङ्गः इत्येते शब्दाः। तत्र शक अन्धुः, कर्क अन्धुः, सीम अन्तः, अत्र सर्वत्र सवर्णदीर्घं बाधित्वा पररूपं भवति। विशिष्य सीमन्तः इत्यत्र अर्थविशेषे एव पररूपं, केशवेशे, केशाः इत्यर्थे केशसम्बद्धं यदस्ति तत्र द पार्टिंग ऑफ द हेयर, तस्मिन् अर्थे एव पररूपं भवति। अन्येषु अर्थेषु सीमा राज्यस्य अथवा राष्ट्रस्य या सीमा तस्याः अन्तः इत्यादि अर्थेषु तु समर्णदीर्घः एव भवति। एवञ्च सीमन्तः, सीमान्तः इत्येतयोः अर्थभेदः भवति। तत्र केनचित् पृष्टमासीत् कर्कन्धूः इत्युक्ते बदरी इत्यस्ति किल इति। कर्कन्धुः, कर्कन्धूः इति उभयमस्ति। सत्यं, तत्र बदरीवृक्षस्य, बदरीफलस्य तथा नाम अस्ति, किन्तु तत्र पररूपस्य अपेक्षा नास्ति। तत्र कर्कान् दधाति इति निष्पत्तिः उच्यते, यत्र कर्क इति शब्दः, धा इति धातुः, तत्र अकारः नास्ति इत्यतः एवं पररूपं नापेक्ष्यते। कर्क अन्धुः इति यत्र अस्ति, अन्धुः नाम कूपः, तत्रैव एवं पररूपम् अपेक्ष्यते इति। हलीशा, मनीषा, लाङ्गलीशा, तत्र मनस् इत्यत्र टिसंज्ञकः अस्ति अस्, तस्य ईकारस्य च पररूपत्वेन ईकारः भवति। पतत् अञ्जलिः, पतञ्जलिः, पतञ्जलिशब्दः अपि पररूपेणैव निष्पादितः। पतन् अञ्जलिः यस्मिन्, अञ्जलिः नमस्कारः अथवा अर्घ्यादि पुष्पादिप्रदानार्थं अञ्जलिः यत्र पतति, परमपूज्यत्वात्, यः अत्यन्तं पूजनीयः, यस्मिन् सर्वेषाम् अञ्जलिः पतति, सः पतञ्जलिः इति निष्पत्तिः। So he who is respected or worshipped or venerated by all, तस्मिन् अर्थे पतत् शब्दः अस्ति, अञ्जलि शब्दः अस्ति। तत्र पतत् इत्यत्र टिसंज्ञा भवति अत् इत्यस्य। अत् अ एतयोः स्थाने अ इति आदेशः भवति। सो पत् अञ्जलिः पतञ्जलिः इति रूपं सिद्ध्यति। सारङ्गः पशुपक्षिणोः इत्यपि उच्यते वार्तिके। साराणि अङ्गानि, सार शब्दस्य विविधाः अर्थाः सन्ति। मृदूनि इति भवति, बलवन्ति इति भवति, श्रेष्ठानि, एक्स्क्विसिट् इति यत् पदम् आङ्ग्लभाषायाम् उपयुज्यते, तस्मिन्नपि अर्थे सारशब्दः अस्ति। एवं भिन्नेषु अर्थेषु निष्पद्यते। तत्र पशुः हरिणस्य प्रभेदः, मृगप्रभेदः सारङ्गः इत्युच्यते, अथवा पक्षी, चातकपक्षिणः सारङ्गः इति नाम विद्यते। तयोः अर्थयोः वाच्ययोः पररूपं भवति। अन्यः कोऽपि अर्थः यदि विवक्षितः तर्हि अत्रापि सवर्णदीर्घः भवति इति तात्पर्यम्। अन्तिमः एकः अंशः आसीत् अयम् आकृतिगणः। आकृतिगणः इत्युक्ते एतत् सदृशाः शब्दाः लोके वेदे वा संस्कृतभाषायां यत्र प्रयुज्यन्ते तेषां साधुत्वसाधनार्थं
अन्यत् किमपि सूत्रं वा वार्तिकं वा न लभ्यते चेत् अस्मिन् गणे तेषां योजनं कृत्वा तेषां साधुत्वं वक्तुं शक्यते इति अर्थः। तत्र उदाहरणत्वेन मार्तण्डशब्दः प्रदर्श्यते। सूर्यः इत्यर्थे मार्तण्डशब्दः अत्यन्तं प्रसिद्धः अस्ति। कथं निष्पत्तिः इति चेत् मृतण्डात् जातः मार्तण्डः तद्धितः। यथा दशरथस्य अपत्यं दाशरथिः, पृथायाः अपत्यं पार्थः इत्यादिषु तद्धितेषु आदिवृद्धिः भवति। मृ इत्यस्य वृद्धौ मार् इति अस्ति। यथा पृ पार्थ, मृ मार्त मार्तण्डः इति। तत्र मृतण्ड इति भवति। मृतण्ड इति कथं? मृत अण्ड। तत्र अस्य विषये बहुभिः तत्र पृष्टं। सूर्यस्य उत्पत्तिः तत्र बहुषु पुराणेषु बहुधा कथाः दृश्यन्ते। पौराणिककथानां इयत्ता इति नास्ति. So I am not saying that this is the only निष्पत्ति for सूर्य. सूर्यस्य उत्पत्ति विषये बहुषु पुराणेषु बहुधा उच्यते, कुत्रचित् कथायाम् एवम् अस्ति। तत्र वाक्यमपि अस्ति, कश्यपः वदति मृतादण्डात् जातः अतः भवान् मार्तण्डः भवतु इत्यादि। सो शब्दः अस्ति, शब्दस्य निष्पत्तिः प्रदर्शनीया इति वैयाकरणानां प्रयत्नः। तत्र मृत अण्ड इत्यत्र सवर्णदीर्घः क्रियते चेत् मृताण्ड, तस्मात् जातः मार्ताण्ड इति दीर्घयुक्तः शब्दः एव सिद्ध्यति। ह्रस्वयुक्तः शब्दः बहुत्र उपयुज्यते। पाणिनीयव्याकरणे अन्येन सूत्रेण ह्रस्वस्य साधुत्वं वक्तुं न शक्यते। अतः शकन्ध्वादिगणे सः शब्दः अस्ति इति मत्वा तत्र पररूपं कृत्वा मृतण्ड शब्दः तस्मात् मार्तण्ड शब्दः निष्पाद्यते इति सिद्धान्तः। अत्र कश्चित् प्रश्नः, डस् पतन् मीन्स् prostrate and do नमस्कारं? Not necessarily. अत्र अंजलिः पतति, अंजलिपातः इत्युक्ते अंजलीनां अंजलिबन्धः इत्येव अर्थः. It's a specific term. Anjalipata does not mean that somebody has to fall and do the namaskaram. Here we are talking only about the anjali. Anjalihi patati ityukte, it's an idiomatic expression. So people fold their hands ityeva arthaha. Okay. अग्रे गच्छामः। अद्य पररूपसन्धेः द्वितीयः भागः। इतोपि एकं सूत्रम् अस्ति पररूपसन्धेः। इत्युक्ते एकमेव सूत्रम् अस्ति इति न, अष्टाध्याय्याम् इतोपि सूत्राणि सन्ति। लघुसिद्धान्तकौमुद्यां तु इतोपि एकं सूत्रं स्वीकृतमस्ति, ओमाङ्गोश्च इति सूत्रम्। एवमेव एङिपररूपम् इति तदनन्तरं सूत्रमेव ओमाङ्गोश्च इति। ओमाङ्गोः इति सप्तमी। ओम् आङ् इति पदद्वयम् अत्र अस्ति। अतः ओमि आङि च। ओम शब्दे परे, आङ् इत्यस्मिन् परे। कस्मात्? आत्, आद् गुणः इत्यतः आत् इति अनुवर्तते। अवर्णात् ओमि आङि च परे पररूपम् एकादेशः भवति इति सूत्रार्थः। यदि पश्यामः, संहिताधिकारः अस्ति, एकः पूर्वपरयोः इत्यपि अधिकारः अस्ति। आद् गुणः इत्यतः आद् इति, एङि पररूपम् इत्यतः पररूपम् इत्यपि अनुवर्तते। पररूपादेशः अनेन सूत्रेण दीयते। ओमाङ्गोः च आत् पररूपम्। सो आत् ओमाङ्गोः पूर्वपरयोः एकं पररूपं भवति इति सम्पूर्णं सूत्रम्। आत् इति पञ्चमी, ओमाङ्गोः इति सप्तमी। सो अवर्णस्य एवम् ओम् आङ् इत्यस्मिन् परे यः वर्णः, तयोः पररूपं भवति इत्यर्थः।
तत्र संहितायां सत्याम् अवर्णात् ओमि आङि ओम इति शब्दः सर्वे जानीमः प्रणवः इति अति प्रसिद्धः शब्दः आङ् इति उपसर्गः तत्र परा अपसम् अनु अव निस्निर् दुस्दुर् वि आङ् इत्यत्र आङ् इति उपसर्गः अस्ति आगच्छति आविशति इत्यादिषु यः आ इति श्रूयते तस्य मूलं रूपं भवति आङ् इति तत्र ङकारस्य हलन्त्यम् इत्यनेन इत्संज्ञा भवति लोपः भवति अतः आ इति श्रूयते इत्यर्थः ओम इत्यस्य उदाहरणं प्रदर्श्यते शिवाय ओम शिवाय ओम नमः इत्यादि प्रसिद्धः वाक्यखण्डः अस्ति शिवाय ओम इति यत्र अस्ति तत्र अवर्णः अस्ति अग्रे ओम इति शब्दः अस्ति तत्र अकार ओकारयोः स्थाने पररूपम् ओकारः भवति सो शिवायोम तः ओम इति यः भागः सः तथैव श्रूयते औकारादेशः न भवति अकाराद् ओकारे परे वृद्धिः प्राप्ता वृद्धिं बाधित्वा अत्र पररूपं विधीयते अकार ओकारयोः स्थाने ओकारः आदेशः भवति शिवायोम नमः सो शिवाय ओम शिवायोम इत्यत्र ओमाङोश्च इत्यनेन पररूपं कृतमस्ति अत्र ओम इत्यस्य सामान्यतः एवं लेखनं प्रसिद्धमस्ति तस्य अस्य कः भेदः इति नास्ति अयं तु लेखनस्य रूढिः इत्येव तत्र ओम इत्यत्र प्रणवे अकार उकार मकाराः सन्ति इति अत्यन्तं प्रसिद्धं तत् तत्र प्रत्येकं वैशिष्ट्यमपि उच्यते अतः वस्तुतः तत्र अ उ ओ इत्यस्ति यत्र अकारः उकारः अस्ति मकारः अस्ति इत्येव तत्र कोऽपि सन्देहः नास्ति लेखने कदाचित् एवं अयं शब्दः अस्माकं धर्मे अत्यन्तं विशिष्टः शब्दः प्रणवः सर्ववेदेषु इति भगवान् आत्मानं प्रणवस्वरूपं कथयति अतः बहु विशिष्टः शब्दः इत्यतः मङ्गलसूचकत्वेन बहुधा प्रयुज्यते इत्यतः लेखने चिह्नविशेषः उपयुज्यते किन्तु शब्ददृष्ट्या यदा पश्यामः तत्र ओ इत्येव अस्ति अतः उभयथा लेखितुं शक्यते उच्चारणं तु ओम इत्येव अतः भेदः नास्ति तत्र भ्रमस्य अपेक्षा अपि नास्ति सो शिवाय ओम शिवायोम अत्र ओमाङोश्च इत्यनेन पररूपं भवति इदं तु सरलमस्ति अग्रिमं यदस्ति आङ् इति तत्र किञ्चित् अवगन्तव्यमस्ति शिवायोम नमः अत्र शिवाय इत्यत्र चतुर्थी कथम् इति प्रश्नः तत्र नमः शब्दः अस्ति इदं पूर्णं वाक्यं न अग्रे किमपि भवति सामान्यतः यथा उक्तं शिवायोम नमः and that is a complete vakya it is not the same so agre om namah shivaya namah ityarthe tatra om iti shabdah madhye upayujyate प्रणवः बहुत्र उपयुज्यते किल नमस्कारादिषु अष्टोत्तर नामावल्यादिषु ओम इति ओम नमः शिवाय इति यदुच्यते तस्यैव शिवाय ओम नमः इत्यपि वक्तुं शक्यते तत्र कदाचित् विशिष्य मन्त्रेषु किं पदक्रमस्य परिवर्तनम् इत्यादि बोधनवेलायां कथनवेलायाम् इत्यादि क्रियते सो ओम नमः शिवाय इज द सेम शिवाय ओम नमः तत्र
पददृष्ट्या अर्थः अथवा तेषां प्रयोगः कुत्र भवति इत्यादि भिन्नं स्यात्। शब्ददृष्ट्या तु अत्र शिवाय नमः इत्यस्मात् तत्र चतुर्थी विभक्तिः अस्ति। अग्रे गच्छामः, यतोहि तत्र ज्ञातव्याः विषयाः इतोपि सन्ति। अग्रिमम् आङ् इत्यस्य उदाहरणं तत्र अग्रे प्रदर्श्यते शिव एहि इति। शिव एहि इति उदाहरणं प्रदर्श्यते ग्रन्थे। तत्र कुत्र अस्ति आङ् इत्येव प्रश्नः। कुत्र अस्ति आङ् इति चेत् एहि इति शब्दः आ प्लस् इहि एहि, आगच्छ इत्यर्थः। यथा गच्छति आगच्छति, एवं एति इण् इति यः धातुः अस्ति तस्मात् आ इति उपसर्गः योज्यते चेत् आगच्छति इत्यर्थः भवति। तस्य लोट्लकारे मध्यमपुरुषे एकवचनान्तं रूपम् इहि इति भवति। एतु इतात् इतां यन्तु, इहि इतात् इतं इत इति रूपाणि भवन्ति। तत्र इण् धातोः रूपम् अस्माभिः एत्येधत्युट्सु इत्यत्रापि दृष्टं। तत्र इण् धातोः लोट्लकारे मध्यमपुरुषे एकवचनान्तं रूपं भवति इहि इति। आ प्लस् इहि इत्यत्र वयं गुणसन्धिं कुर्मः चेत् एहि इति भवति। एवं च अत्र आङ् इति साक्षात् आकाररूपेण न दृश्यते, अपि तु एहि इत्यत्र आङ् अस्ति। इदानीं प्रश्नः, एहि इत्यत्र आ इति आसीत्, इकारः आसीत्, उभयोः एकादेशः एकारः कृतः अस्ति। सः इदानीं तस्य किं स्थानं? So it is like merging, we are merging the two letters. यत्र यत्र एकादेशः क्रियते तत्र सर्वत्रापि उभयोः स्थाने यः एकः आदेशः क्रियते सः कस्य भागः भवति? पूर्वस्य भागः भवति वा परस्य भागः भवति वा इति प्रश्नः। तत्र एकं सूत्रमस्ति। वस्तुतः पूर्वमपि इदम् उक्तमासीत् एकवारम्। एकः पूर्वपरयोः इति समनन्तरम् अस्ति अन्तादिवच्च। एकः पूर्वपरयोः अन्तादिवच्च षत्वतुको रसिद्धः इति सूत्रत्रयं सामान्यतः एकादेशः कीदृशः भवति इति वदति। एकः पूर्वपरयोः इत्यनेन किमुच्यते? अस्मिन् अधिकारे ये ये आदेशाः उच्यन्ते ते पूर्वपरयोः एकादेशाः भवन्ति। सः एकादेशः कीदृशः भवति इति इदानीम् अनेन सूत्रेण उच्यते अन्तादिवत् च इति। 84 ऐ एम् सारी, अत्र वस्तुतः सूत्रसङ्ख्या एकः पूर्वपरयोः इति तु 6184, अन्तादिवच्च इति 6185। योऽयमेकादेशः सः पूर्वस्य अन्तवत् परस्य आदिवत् स्यात् इति सूत्रार्थः उच्यते। कः अर्थः इति अग्रे वयं पश्यामः। अतिदेशसूत्रम्, यदि स्मरन्ति आदौ पीठिकाकाले उक्तमासीत् सूत्रं षड्विधं भवति। संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च। तत्र संज्ञासूत्राणि बहूनि दृष्टानि, परिभाषासूत्राणि दृष्टानि, विधिसूत्राणि दृष्टानि, अधिकारसूत्राणि अपि ज्ञातानि। प्रायः इदमेव लघुसिद्धान्तकौमुद्यां प्रथमम् अतिदेशसूत्रम्। अतिदेशः इत्युक्ते एकस्मिन् अन्यधर्म आरोपः। Superimposing the properties or the attributes of one on another is called atidesha. अत्र अन्तवत् आदिवत्, अन्तादिवत्,
आदिवत् भवति अन्तवद् भवति इत्यनेन अतिदेशः क्रियते। कस्य अतिदेशः इति चेत् अत्र अयमेव एकादेशः किल, पूर्वं परं पूर्वपरयोः एकः आदेशः। तत्र किं भवति इति चेत् एषः आदेशः पूर्वस्य अन्तवद् भवति एवं परस्य आदिवद् भवति। When we have done an ekadesha, we can no longer distinguish between the two parts. But this ekadesha can behave like the ending of purva or the beginning of para. Yatha उदाहरणं पश्यामः, ब्रह्म ऋषिः ब्रह्मर्षिः इत्यत्र गुणसन्धिः कृतः। इदानीं किमस्ति अत्र, किं किं पदम् इति चेत् ब्रह्मर्षिः इत्यपि छेदः कर्तुं शक्यते। एकादेशः कः? अर् इति एकादेशः पूर्वस्य अन्तवद् भवति। It behaves like the ending of purva, which means the properties of Brahma can be superimposed on this Brahmar. पूर्वस्य अन्तवत्, सः अन्तवद् भावः इत्युच्यते। अथवा किं कर्तुं शक्यते? ब्रह्म अर्षिः। सो अर् इति परत्र गच्छति चेत् ऋषिः इत्यस्य ये धर्माः ते अर्षिः इत्यत्रापि प्राप्तुं शक्यन्ते। So what Antadivacha says is, this ekadesha, after you do the ekadesha, you can treat the ekadesha as a part of the first word and impose the properties of the first word on it, or you can treat it as a part of the second word and impose the properties of the second word on it. कुत्र अपेक्षा भवति तत्र सामान्यतः तस्य अपेक्षा भवति सर्वत्र भवति इति न, यत्र अपेक्षा अस्ति, यथा इदानीं प्रदर्श्यते तत्र एवं अतिदेशं कृत्वा पूर्वस्य वा परस्य वा धर्माः एकादेशे अतिदेष्टुं शक्यन्ते इति सूत्रस्य अर्थः। उभयथाश्रयणे नान्तादिवद्भावः इति नियमः अस्ति। समानकाले उभयं न भवति। You cannot make it as Brahmar Arshihi. Either you take it to the previous or you take it to the later and achieve what we are trying to achieve. अत्र अस्मिन् स्तरे तु किञ्चित् थियरिटिकल् ज्ञानमेव प्राप्यते। अस्य प्रयोजनानि कानि इति अग्रे यथा यथा व्याकरणस्य अधिकसूत्राणाम् अध्ययनं कुर्मः तदा एव ज्ञायते। So it's a bit of an abstract concept. It is okay if you don't understand it fully now. I will show a few examples, one example each. एकम् उदाहरणं तु पश्यामः, किन्तु तस्य किं प्रयोजनं, कुत्र कुत्र प्रवृत्तिः भवति इत्यादि अग्रे ज्ञायते। इदानीम् एकम् उदाहरणं पश्यामः, किम् अस्ति, किमर्थम् इदम् उच्यते इति। राम इति शब्दः अस्ति, प्रातिपदिकं भवति, अकारान्तं प्रातिपदिकं। तस्मात् प्रथमा विभक्तौ द्विवचने औ इति प्रत्ययः अस्ति, सः सुप् प्रत्ययः। सु औजस् अम् औच्छस् इत्यादि सुप् प्रत्ययः अस्ति। राम इति प्रातिपदिकं, औ इति सुप् प्रत्ययः अस्ति। राम औ इत्यत्र वृद्धिरेचि इत्यनेन वृद्धिः क्रियते चेत् रामौ इति भवति। रामः रामौ रामाः, तत्र रामौ इति एवमेव सिद्ध्यति। राम इति प्रातिपदिकं, औ इति प्रत्ययः, रामौ इति रूपम्। इदानीम् अन्तादिवच्च इत्यनेन किमुच्यते? अत्र रामौ इत्यत्र अन्तवद्भावः आश्रीयते चेत् रामौ इति प्रातिपदिकम् इत्येव स्वीकर्तुं शक्यते। यदि तदाश्रयेण किमपि कार्यं क्रियते, it depends on what actually you are trying to achieve.
So you can say Ramau, you can bring the aukara to the purva and you can say Ramau iti pratipadikam. यदि तत्र किमपि कार्यम् अस्ति तर्हि अत्रापि कर्तुं शक्यते. प्रत्ययभागे किमपि नास्ति. अथवा राम इति स्वीकृत्य औ इति प्रत्ययभागः, तर्हि अत्र यः प्रत्ययः आसीत् स एव प्रत्ययः इति प्रत्ययत्वम् अपि अतिदेष्टुं शक्यते. So once you do the ekadesha, you can still get the attributes of the pratipadika here. You can also get the attributes of the pratyaya. Though we have merged them together, it still has the possibility of getting these two. किमर्थमिदम् अपेक्ष्यते इति चेत् सुप्तिङन्तं पदम् इति पदसंज्ञा दीयते. पदसंज्ञा कस्य भवति? सुप् अन्ते यस्य सः सुबन्तः, सुबन्तस्य एव पदसंज्ञा भवति. अत्र यदि सुप्रत्ययः प्रदर्शयितुं न शक्यते, if there is no sup, you have this sup has merged with something else. Now if you say this is no longer a sup pratyaya, not just here, yatra yatra adeshah kriyate tatra sarvatrapi ayam prasangah bhavati, तदा तु सुबन्तत्वं न भवति. अतः अत्र किं क्रियते? आदिवद्भावः परस्य आदिवद् भवति. सो परस्य सुप्रत्ययस्य ये धर्माः ते अत्रापि अतिदिश्यन्ते. Remember here, though it looks like this au and this au are the same, this au is originally a supratyaya. Ayam aukarah bhinnah, saha ubhayoho ekadeshatvena praptah, tatra purvasya dharmaah atidishyante. So sup adivadbhavam ashritya atra padasamnya vaktum shakyate. Sup ante yasya saha subantah iti. Suptingantam padam इति पदसंज्ञां साधयितुम् इदम् अपेक्ष्यते. केवलम् अत्र इति न, अत्र तु उभयत्र औ अस्ति, किन्तु सप्तमी विभक्तौ किं भवति? राम इ इति प्रत्ययः, तत्र ङि इति सुप् प्रत्ययः. तत्र गुणं कुर्मः चेत् रामे इति भवति. अत्र कुत्र अस्ति सुप् प्रत्ययः? इदं कथं सुबन्तं भवति इति प्रश्नः तु भवत्येव. तर्हि किमुच्यते? अत्र राम ए यः एकादेशः, कः एकादेशः? एकाररूपः एकादेशः पूर्वस्य अन्तवद् भवति, परस्य आदिवद् भवति. अत्र परस्य आदिवद् भवति इत्युक्त्वा परः यः सुप्रत्ययः तस्य धर्मः नाम सुप्त्वम्. The attribute of being a sup pratyaya is brought from the pratyaya on to the ekadesha. How this sutra allows us to do it? Antadivaccha iti sutrena adivadbhavam ashritya asya subantatvam uchyate. Anyatha atra sakshat supratyayah na drishyate. The supratyaya has been lost or it has been modified. Okay, tadartham idam sutram asti antadivaccha iti. Isn't it intuitive? Why do we need antadivaccha? Exactly, it is intuitive. A lot of intuitive things are also spelt out in Panini to make sure they are clear. A lot of such things where we say it is intuitive because we are used to behaving like that. But there are two reasons why Panini calls them out. So there is one more very popular atidesha called sthanivad bhavaha. Adeshaha sthanivad bhavati iti. Tatrapi samanya jnanenaiva tat labhyate iti bhati. Kintu ekam yadyapi samanya jnanena labhyate shastre tasya nirvachanam kriyate. Dvitiyam asya निषेधः यदि वक्तव्यः तर्हि विधिः तु वक्तव्यः. There are some cases where specifically in the Shastra you have to prevent this automatic transfer, even though you assume that okay, it seems intuitive that
whatever was there original is being transferred. There are some contexts where we say it will not be transferred. So to make sure that nishedha happens, the vidhi evam bhavati kanachit na bhavati. यथा मया उक्तम उभयत आश्रयणे अंतादिवद्भावः नास्ति. If you are trying to do something using both, then you will not have antadivadbhava ityadi nishedhaः santi. तदर्थम इदं सूत्रम अपेक्ष्यते. अत्र राम इति किम इति चेत् किमपि नास्ति. तत्र तम आश्रित्य अस्माभिः किमपि न क्रियते. एकादेशं परत्र स्वीकृत्य परस्य ये धर्माः ते अत्र उच्यन्ते इत्येव. चकारस्य अत्र विशिष्टं किमपि प्रयोजनं नास्ति इति मन्ये. अन्तादिवत् एकः पूर्वपरयोः एकादेशः भवति, स च अन्तादिवत् भवति इति पूर्वतनसूत्रेण सह समुच्चयः एव विशिष्टः, कोऽपि अर्थः अत्र नास्ति. ओके, सो इदानीं किमर्थम् इदम् अन्तादिवच् इति सूत्रम् अस्माभिः अध्येतव्यम् इति चेत् तदेव आङ् इति उपसर्गः अस्ति. इहि इति धातुः, धातुरूपम् इण् धातुः तत्र लोट्लकारे इहि. तत्र आद् गुणः इत्यनेन गुणसन्धिं कुर्मः चेत् एहि इति भवति. इदानीं पुनः अत्र किं कर्तुं शक्यते? ए इति यः एकादेशः सः पूर्वस्य अन्तवद् भवति इत्यनेन अयमेव आङ् उपसर्गः इति अभिज्ञातुं शक्नुमः. The आङ्, the identity of this as the ang upasarga is transferred to the ekadesha. E ityeva idanim ang upasargah iti vaktum shakyate. Katham antavad bhavena. पूर्वस्य अंतवद् भवति इति अंतवद् भावम् आश्रित्य एकारः आङ् उपसर्गवद् भवति. So the other possibility, you can take it off and say this is only a dhatu. एहि इति ये इति धात्वंशे स्वीकुर्मः चेत् धातुत्वम् अपि भवति. किन्तु इदानीम् अस्माभिः किमिष्यते? अत्र आङ्त्वम् अस्ति. यद्यपि तत्र आ इति न श्रूयते, तथापि अत्र आङ्त्वम् अस्ति. अतः ओमाङ्गोश्च इतः पूर्वं शिव एहि इत्यत्र अकारः अस्ति चेत् ओमाङ्गोश्च इत्यनेन पररूपं भवति. Right? So Shiva ehi, we are going back to Omangoscha. So a iti avarnaha, e iti ang upasargaha. यदि साक्षात् इदम् उदाहरणं प्रदर्श्यते सर्वेपि पृच्छन्ति कुत्र अस्ति आङ्, न दृश्यते इति. तदर्थमेव मध्ये अन्तादिवच् इति वक्तव्यम्. तत्र आ इहि एहि इति गुणसन्धौ कृते अन्तादिवद्भावम् आश्रित्य अत्र आङ्त्वम् उच्यते. सो शिव एहि आत् आङ् इत्यस्मिन् उपसर्गे परे पररूपम्, परस्य यद्रूपम् एकारः सः अत्र आदेशः भवति. सो शिवेहि इति रूपम्. अकार एकारयोः स्थाने एकार आदेशः भवति. सो ओमि आङ् च आत् परे पररूपम् एकादेशः स्यात्. ओम इत्यस्य उदाहरणं शिवाय ओम शिवायोम. आङ्ः उदाहरणं शिव एहि शिवेहि. Is this reverse order like शकन्धुः? नास्ति. अत्र तु सूत्रे साक्षात् आङि परे इत्येव उच्यते. तत्र सिद्धरूपं न दीयते. अत्र यत्र यत्र भवति तत्र सर्वत्रापि शिव एहि शिवेहि एवं यत्र यत्र तादृशः आङ् अस्ति तत्र सर्वत्रापि इदं भवति. आङ् कथमस्ति इति अवगन्तुम् अस्माभिः अन्तादिवद्भावः ज्ञातव्यः. तावदेव. तर्हि शिवाय ओम शिवायोम शिव एहि शिवेहि शिव आगच्छ इति. सो इदमेव ओमाङ्गोश्च इत्यस्य
अत्र कश्चित् प्रश्नः अस्ति आङ् उपसर्गे इत् संज्ञा या अस्ति आङ् इत्यत्र ङकारः तस्य विशेषः अस्ति वा इति अस्ति तस्य विषये वस्तुतः अग्रे अस्मिन्नेव अध्याये अग्रे यदा वयं प्रकृतिभावं पश्यामः तत्र निपात एका जनाङ् इति सूत्रे अस्ति तत्र वयं आङ् इत्यस्य केवलम् आ इत्यस्य कः भेदः तस्य ङकारस्य प्रयोजनं किम् इति पठिष्यामः ओके कश्चित् प्रश्नः he has आङ् उपसर्ग what is the use of it उपसर्गस्य प्रयोजनं तु तत्र अर्थभेदः एव इहि इत्युक्ते गच्छ इत्यर्थः आङ् उपसर्गे कृते आगच्छ इति अर्थः उपसर्गबलात् तत्र अर्थः भिद्यते ओके इदानीं प्रश्नः तत्र कैश्चित् पृष्टमपि अन्येन रूपेण देवालयः इत्यत्र कः सन्धिः इति प्रायः इतः पूर्वम् अयं प्रश्नः भवति चेत् तत्र सन्देहस्य आस्पदमेव न भवति किमर्थं सवर्णदीर्घसन्धेः उदाहरणम् इति सर्वत्र उच्यते अथवा देव आगच्छ शिव एहि इत्यपेक्षया शिव आगच्छ इति वदामः चेत् तत्र कः सन्धिः देवालयः इत्यत्रापि समानं देव इत्यस्ति अत्र आ इति अयमेव आङ् इति उपसर्गः लीलये इति धातुः आलयः इत्यत्र आङ् अस्ति आगच्छ इति वदामः चेत् तत्रापि आङ् अस्ति देव आगच्छ देव तत्र देव इति सम्बोधनम् अथवा देवस्य आलयः देवालयः इत्यत्र कः सन्धिः किमर्थं प्रश्नः अकस्सवर्णे दीर्घः इति अग्रे वयं पठिष्यामः सवर्णदीर्घसन्धिः तत्तु अस्त्येव किन्तु इदानीमेव पठितम् ओमाङ्गोश्च आङि परे यत्र अवर्णात् आङ् इति अस्ति तत्र पररूपं भवेत् वा इति प्रश्नः उभयथापि रूपं तु समानमेव भवति देव आलयः इत्यत्र पररूपं कुर्मः चेदपि देवालयः इत्येव भवति सवर्णदीर्घं कुर्मः चेदपि तदेव भवति किन्तु किं वक्तव्यं यदा सूत्राणि पठामः तत्र संशयः भवति तत्र सवर्णदीर्घः वा पररूपं वा इति प्रश्नः तदर्थं वस्तुतः तत्र लेखाः एव सन्ति अयं प्रश्नः पूर्वं बहुभिः विद्वद्भिः अपि विचारितः तत्र सम्भाषणसन्देशे केभ्यश्चित् वर्षेभ्यः प्राक् चन्द्रशेखरभट्टानां मम गुरुवर्याणां लेखः तेषां सकाशादेव व्याकरणम् अधीतं तेषां कश्चित् विद्वत्पूर्णः लेखः विद्यते तत्र लिङ्क् अपि अत्र अस्ति इदम् अप्लोड् करिष्यामि एकवारं पठन्तु देवालयः इत्यत्र कः सन्धिः इति स एव विषयः जनार्दन हेगडे वर्यैः भाषापाकः इति ये सम्भाषणसन्देशं पठन्ति ते जानीयुः तत्र प्रतिमासं सम्भाषणसन्देशपत्रिकायां भाषापाकः इति एकः लघुलेखः भवति तत्र गुरुशिष्ययोः सम्भाषणरूपेण बहवः व्याकरणविषयाः प्रतिपाद्यन्ते महोदयेन पुस्तकरूपेण अपि तेषां सङ्ग्रहः भाषापाकः इति प्रथमभागः द्वितीयभागः तृतीयभागः अपि वस्तुतः इदानीं प्रकाशितः अस्ति तत्र अयमेव प्रश्नः विचारितः तत्र भागद्वये विचारितः अस्ति देवालयः इत्यत्र कः सन्धिः इति अत्र तस्यापि लिङ्क् अस्ति मम इयम् अपेक्षा ये छात्राः सन्ति तेषु कश्चित् काचिद्वा इदं पठित्वा तत्र प्रथमः लेखः किञ्चित् प्रौढभाषया लिखितः किन्तु पठनं कुर्वन्तु तेन ज्ञानं भवति
नो चेत् अत्र भाषापाके तु सरलभाषया एव अस्य विवरणं दत्तम् अस्ति. So what I want you to do is please read these two articles and summarize it for the class. Okay, so you can volunteer, right? किन्तु संस्कृतभाषया सरलसंस्कृतेन इदं पठित्वा तत्र किम् उक्तम् अस्ति, देवालयः इत्यत्र कः सन्धिः इति विषयं प्रतिपादयन्तु इति vadami. So I am giving it as an assignment. So please read up these two articles, try to understand what they are saying and try to present it in class. So we can have, if there are too many people, I will have to pick one or two. But if you are ready, so please read these up, and if you are ready to present this in class, please send me a message. Email dwara va, WhatsApp, Telegram, कुतश्चित् मां वदन्तु. कति जनाः सन्ति इति दृष्ट्वा द्वयोः वा त्रयाणां वा, we can try to have 2 or 3 people. Maybe एकेन संस्कृतभाषया अपरेण आङ्ग्लभाषया विवरणं दीयते चेत् सर्वेषाम् उपयोगाय भवति. अग्रिम शुक्रवासरे वर्गस्य आदौ वा अन्ते वा we will have 15 minutes for this, where we will try to analyze what has been told about this. So if you are interested, please read it and then you can let me know. You don't have to let me know now. एकवारं पठित्वा यदि वक्तुम् इच्छन्ति, प्रस्तावं कर्तुम् इच्छन्ति, मां सूचयन्तु. So again, I'll tell right now, please don't be disappointed if there are too many people. I may not be able to give a chance to everybody at once, but we will have other such activities. It's very, very important to read up. इदानीं तु व्याकरणशास्त्रस्य किञ्चित् किञ्चित् परिचयः भवति, अतः यत्र सूत्रविषये एतादृशी चर्चा भवति तेषां पठनाय अवगमनाय प्रयत्नः सर्वैः करणीयः इति इच्छया दीयते. अस्तु, पठित्वा मां सूचयन्तु. सो अत्र केनचित् पृष्टमासीत्, अत्र आगच्छ इत्यत्र किं भवति इति. समानम् उत्तरम्, एकत्र उत्तरं जानीमः चेत् सर्वत्र तदेव उत्तरं भवति. अन्यः प्रश्नः, शिवेः इत्यत्र एङि पररूपं भवति वा इति. तत्र उपसर्गः नास्ति. अवर्णान्ताद् उपसर्गाद् एङादौ धातौ परे एव पररूपस्य प्रसक्तिः, अतः शिवेः इत्यत्र पररूपस्य प्रसक्तिः नास्ति. अद्य एतावदेव. सो सन्धि योजनस्य विभजनस्य च अभ्यासः अस्ति. पररूपसन्धिः अत्र समाप्तः. अग्रे सवर्णदीर्घसन्धिः, पूर्वरूपसन्धिः इति सन्धिद्वयम् अस्ति. तदनन्तरं प्रकृतिभावः अस्माभिः अधीयते. So I will, as I said, I will upload the slides and exercises, all other materials by tomorrow or maximum by Sunday. Okay. Mangalam kurmah. Anantaram prashnaah santi chet uttaram dasyami. Yena akshara samamnayam adhigamya maheshwarat kritsnam vyakaranam proktam tasmai paninaye namaha. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्. नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्. इतोपि प्रायः 10 निमेषाः सन्ति. ये प्रश्नाः सन्ति तेषाम् उत्तरं दातुं प्रयते. Can an it also be a T इति प्रश्नः. इत् संज्ञकः वर्णः टि संज्ञकः अपि भवितुमर्हति वा इति. भवितुम् अर्हति. Okay, so because there is no restriction on it, they are two totally independent samnyas. Normally what happens is it samnyaka varnaah ye santi te jhatiti lupyante. अतः तस्मिन् स्तरे यत्र it संज्ञा अस्ति तत्र अन्या कापि संज्ञा न दीयते. तत्र महाभाष्ये क्रमः उच्यते. उपदेशोत्तरकाला it संज्ञा,
इत्संज्ञोत्तरकालम् अन्याः संज्ञाः। इदानीं यत्र कुत्रापि यः कोऽपि शब्दः अस्ति तत्र आदौ इत्संज्ञां कृत्वा इत्संज्ञकवर्णस्य लोपं कृत्वा तदनन्तरमेव अन्याः संज्ञाः धातुः प्रातिपदिकं प्रत्ययः यः कोऽपि भवतु तादृशसंज्ञाः तदनन्तरम् एव भवन्ति इति सामान्यतः विशेष्य हलन्त्यम् इति संज्ञा अथवा उपदेशे अजनुनासिक इति। अतः यदि तस्य वर्णस्य इत्संज्ञा भवति सः झटिति लुप्यते। तत्र टिसंज्ञा द्रष्टव्या चेत् लोपानन्तरं यत् शिष्यते तस्यैव टिसंज्ञा भवति। What is the homework to be discussed this Sunday? The exercises of last class and this class. So पररूपसन्धेः गतवर्गस्य यः अभ्यासः अस्य वर्गस्य यः अभ्यासः तेषां चर्चा भविष्यति। मया उक्तं पुनः तदेव पृच्छ्यते तत्र PDF इति श्वः अभ्यन्तरे I will upload the full slides. The exercises of first class are already available and the exercises for this class will also be uploaded immediately. Okay. I had sent these two lessons by email earlier. Even if you have not received it, by tomorrow we'll upload it in the class. अस्तु तर्हि अत्र समापयामः। अग्रे भानुवासरे अभ्यासचर्चा भविष्यति, सोमवासरे वर्गः भविष्यति।